लक्ष्मी च वदनान् वहोरात्रे पार्श्वे नक्षत्राणि व्यातं मा शन्निकाणाम् ॐ वैकाण सर्वलोकं वैकाणा ॐ आसहो सुसानो भृगवो न भीमो घनागनः शोभरजगिनाम्बा शङ्क्रन्दनो निविकवीरः शतपुंसेन शाकवन्द्रः शङ्क्रन्दनेनानिविकेण शुना युद्गारेण स्वनेन निशुना तन्द्रेण जयत्तत्सत्वं युधो नरकुते सैकते सनकङ्गवेशीसकं चैन्द्रो गणेन शाकं सृष्टाजपपाहो सर्दिर्ना प्रतिहिता विरस्तात् बृहस्पते परदीया रथेन वितानपवादमानः प्रभञ्जनसेनाः प्रवृजकविद्यवितारथानाम्बा बालाविजनास्तवीरः प्रवीरः सास्वान्वाजी सा मानवग्राभिवीरो विश्वास गोत्रविदङ्गो विदम्बजबाहो जयन्तिवृन्दमो सेवको सजाता अनुवीरितो सखायो विगोत्राणि शासागाः मानोदयो